तमाय कर्मणे आप्याय त्वमग्नेव भावमोजस्वरी महेश्वरी कदावकेन देवान्मायकमावस्तेन दीचकमाकाचं रुद्रस्य हेति परिहारणस्यावस्मिन्नोपरस्यावरत्वैर्यजमानस्य पशवजुवाहि हरिः ओम् अग्न्यायाविवीचये गृहाणो अव्यदाते निरोधासस्य महेशे हरिः ओम् तन्नो देवीरविष्टयामो भवन्तमेतये कन्योर्विष्णवन्वरः हरिः ओम् ओमित्यग्रे व्याहरेत् नमैति पश्चात् नारायणायेति हरिष्ठाय ओमित्येकाक्षरम् नमैति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याक्षरम् पदम् यो वै नारायणस्याक्षरम् पदमध्येति अलमम् प्रवसतमायुरिहि विन्दते प्राजापत्यम् रायस्पोषम् बहुभज्यम् ततो कृतत्वतम्